हनुमान् सीतामिव त्वां चिरविप्रयुक्ताम् पादावनि प्रत्ययितो हनुमान् सीतामिव त्वां चिरविप्रयुक्ताम् पादावनि प्रत्ययितो हनुमान् सीतामिव त्वां चिरविप्रयुक्ताम् प्रणम्य पौलस्त्य रिपोरुदन्तम् विज्ञापयामास विनीतवेषः प्रणम्य पौलस्त्यरिपोरुधन्तम् विज्ञापयामास विनीतवेषः प्रणम्य पौलस्त्यरिपोरुधन्तम् विज्ञापयामास विनीतवेषः तवाभिषेकान्मणिपादरक्षे मूले निषेकादिव वृद्धियोगात् तवाभिषेकान्मणिपादरक्ष्ये मूले निषेकादिवरुद्धियोगात् तवाभिषेकान्मणिपादरक्षे मूले निषेकादिववृद्धियोगात् ಈ ನಿರ್ಯಾತನ ಪದ್ಧತಿ 2 ಸಲ ಆಯ್ತು. ಇದು 3ನೇ ಸಲ ನಾನು ಹೇಳ್ತಾ ಇರೋದು. 220 ತನಕ 221ರಿಂದ ಮುಂದಕ್ಕೆ 2ನೇ ಸಲ ಹೇಳ್ಬೇಕು. ಸೊ ಅದರಿಂದ ಎಲ್ಲರೂ ಮ್ಯೂಟ್ ಮಾಡ್ಕೊಳ್ಳಿ. 220 ತನಕ ಉದ್ದಕ್ಕೂ ಹೇಳ್ಬೇಡ. ನಾನು ಮೊದಲಿಂದನೇ ಮತ್ತೆ ಹೇಳ್ತೀನಿ. ನಿರ್ಯಾತನ ಪದ್ಧತಿ ಅಭಿಷೇಕೋತ್ಸವ ತಸ್ಮಾತ್ ಯಸ್ಯ ನಿರ್ಯಾತನೋತ್ಸವ ಅತ್ಯರಿಚ್ಯತಾಂ ವಂದೇ ಭವ್ಯಾಂ ಭರತ ದೇವತಾಂ उपास्य वर्षाणि 14 उत्तरकोसलस्थाः सनन्दनाद्यैरपि दुर्विगाः सान्तानिकं लोकमवापुरग्र्यम् पदावनि प्रत्ययितो हनुमान् सीतामिव त्वां चिरविप्रयुक्ताम् प्रणम्य पौलस्त्य रिपोरुदन्तम् विज्ञापयामास विनीतवेषः तवाभिषेकान्मणिपादरक्षे मूले निषेकादिव वृद्धियोगात् जहुस्तदैवत्रिदशाङ्गनानां प्रम्लानतां पत्रलतां कुराणीं सर्वतस्तदभिषेकवासरे सम्यगुद्धृतसमस्तकण्टके राघवस्य विपिनेषु पादुके यत्र कामगमता व्यवस्थिता किं 14 वत्सरैः नित्यमेव मणिपादुके युवां पादयोस्त्रिभुवनाधिराजयोः यौवराज्यमधिगच्छ तं स्वयं रामस्य राक्षसवधत्वरितस्य काले पादावनि प्रकटयन्निव पार्ष्णिगुप्तिम् आचित्रकूटमधिगम्य शशंसवार्ताम् अव्याहतत्त्वदभिषेकमृदङ्गनादः भद्राणि देवि जगतां प्रतिपादयिष्यन् प्रागेव येन भवतीं भरतोऽभ्यषिञ्चत् मन्ये कपीश्वर विभीषणयोर्यथावत् सन्दन्यते स्म तत एव किलाभिषेकः संभिद्यमानतमसा सरयूपनीतैः संवर्धितस्तव शुभैरभिषेकतोजैः मन्ये बभूव जलधिर्मणिपादरक्षे रामास्त्रपावकशिखाभिरशोषणीयः पदावनि त्वदभिषेण मङ्गलार्थम् निरीशतं वृषमताड्यतयत्प्रतीकैः आकर्ण्य तस्य सहसा तुमुलं निनादम् लङ्काकवाटनयनानि निमीलितानि 220ನೇ ಶ್ಲೋಕ ಆಯ್ತು. 221 ಇದು 2 ಸಲ ಹೇಳೋಣ. ಅಲ್ಲ, 2 ಲೈನ್ ಸೇರಿ ಹೇಳ್ತೀನಿ. ಒಂದ್ಸಲ ಹೇಳಿದಾಗಿದೆ. तापोद्गमस्त्वमदभिषेक जलप्रवाहैरुत्तारितस्त्वरितम् उत्तरकोसलेभ्यः तापोद्गमस्त्वदभिषेकजलप्रवाहैः उत्सारितस्त्वरितम् उत्तरकोसलेभ्यः तापोद्गमत्वदभिषेकजलप्रवाहैः उत्सारितस्त्वरितमुत्तरकोशलेभ्यः देवे चिराय रघुपुङ्गमपादरक्षे लङ्कावरोधसुदृशां हृदयेषु वासम् लेभे चिराय रघुपुङ्गवपादरक्षे लङ्कावरोधसुदृशां हृदयेषु वासम् लेभे चिराय रघुपुङ्गवपादरक्षे लङ्कावरोध सुदृशां हृदयेषु वासम्
आवर्जितं विधिविधा मणिपादरक्षे पद्मासनप्रियसुतेन पुरोहितेन आवर्जितं विधिविधा मणिपादरक्षे पद्मासनप्रियसुतेन पुरोहितेन आवर्जितं विधिविधा मणिपादरक्षे पद्मासनप्रियसुतेन पुरोहितेन आसीन्निधानमभिषेकजलं त्वदीयं रक्तं चरनोदकानाम् आसिन्निदानमभिषेकजलं त्वदीयं नक्तञ्चरप्रणयिनी नयनोदकानाम् आसिन्निदानमभिषेकजलं त्वदीयं नक्तं चरप्रणयिनी नयनोदकानाम् देवि त्वया स्वपनसम्पदि संश्रितायां दग्धे पुरे दशमुखस्य बलिमुखेन देवि त्वया स्तपनसम्पदि संस्थितायां दग्धे पुरे दशमुखस्य बलिमुखेन देवि त्वया स्नपनसम्पदि संश्रितायां दग्धे पुरे दशमुखस्य वलीमुखेन आसीत् ततः प्रभृति विश्वजनप्रतीतम् अध्योऽग्निरित्यमिथतं वचनं मुनीनाम् आसीत् तत्प्रभृति विश्वजनप्रतिप्रतीतम् अभ्योऽग्निरित्यमिथतं वचनं मुनीनाम् आसीत् ततः प्रभृति विश्वजनप्रतीतम् वितथं वचनं मुनीनाम् आयोध्यकैस्तदभिषेकसमिद्धहर्षैः आध्मापिता श्रुतिसुखं ननु ते तदानीम् अयोध्यकै त्वदभिषेकसमिद्धहर्षै अयोध्यन दೊಡ್ಡನ दीर्घ अयोध्यकै त्वदभिषेकसमिद्धहर्षैः आध्यापिता श्रुतिसुखं ननु ते तदानीम् आध्मापिता भवतु आत्मापिता ಅಂತ ಇದೆ ನಮ್ಮ आत्मापिता आयोध्यकैस्तदभिषेकसमिद्धहर्षैः आत्मापिताः श्रुतिशुकं ननु ते तदानीम् रामस्य रक्तशिरोलवनेऽप्यशाम्यन् तेषां ध्वनिर्विजयत शङ्करवो बभूव रामस्य शिरोलवनेऽप्यशाम्यन् येषां ध्वनिर्विजयशङ्करवो बभूवः रामस्य राक्षसरोलवनेऽप्यशाम्यन् येषां ध्वनिर्विजयशङ्करवो बभूव प्रथयितुमभिषेकं पादुके तावकीनां दुरितशमनदक्षे दुन्दुभौ तड्यमाने प्रथयितुमभिषेकं पादुके तावकीनम् दुरितशमनदक्षे दुन्दुभौ ताड्यमाने प्रथयितुमभिषेकं पादुके तावकीनं दुरितशमनदक्षे दुन्दुभौ ताड्यमाने सपदि परिगृहीतं साध्वसं देवि नूनं दशवदनवधूनां दक्षिणैर्नेत्रकोशैः सपदि परिगृहीतं साध्वसं देवि नूनं दशवदनवधूनां दक्षिणैर्नेत्रकोशैः सपदि परिगृहीतं साध्वसं देवि नूनं दशवदनवधूनां दक्षिणैर्नेत्रकोशैः रघुपतिपदरक्षे रत्नपीठे यथा त्वाम् अखिलभुवनमान्याम् अभ्यषिञ्चत् वसिष्ठः रघुपतिपदरक्षे रत्नपीठे यदा त्वाम् अखिलभुवनमान्याम् अभ्यषिञ्चत् वसिष्ठः रघुपतिपदरक्षे रत्नपीठे यदा त्वाम् अखिलभुवनमान्याम् अभ्यषिञ्चद्वसिष्ठः
दशमुखमहिषीभिर्देवि बाष्पायिताभिः स्तनयुगमभिषेक्तुं तत्क्षणादन्वमंस्ताः दशमुखमहिषीभिर्देवि बाष्पायिताभिः स्तनयुगमभिषेक्तुं तत्क्षणादन्वमंस्ताः दशमुखमहिषीभिर्देवि बाष्पायिताभिः स्तनयुगमभिषेक्तुं तत्क्षणादन्वमंस्ताः रामास्त्राणि निमित्तमात्रमिहते लब्धाभिषेका स्वयं रक्षस्तत्क्षपयां चकार भवति भद्रासनस्थायिनी रामास्त्राणि निमित्तमात्रमिहते लब्धाभिषेका स्वयं रक्षस्तक्षपयां चकार भवति भद्रासनस्थायिनी रामास्त्राणि निमित्तमात्रमिहते लब्धाभिषेका स्वयं रक्षस्तत्क्षपयां चकार भवति भद्रासनस्थायिनी यद्दोष्णामतिवेलदर्पदवतुज्ज्वालोष्मलानां तदा निष्पिष्टैः खलधौतशैलशिखरैः कर्पूरचूर्णायितम् यद्धोष्णामतिवेलदर्पधवधु ज्वालोष्मलानां तदा निष्पिष्टैकलधौतशैलशिखरैः कर्पूरचूर्णायितुम् इतम् ज्वालोष्मलानां तदा निष्पिष्टैः कलदौतशैलशिखरैः कर्पूरचूर्णायितम् श्रुत्वैवं हनुमन्मुखात् रघुपतेः प्रत्यागतिं तत्क्षणात् आसीदद्भरतानुवर्तनवशातारूढकुम्भस्थलाम् श्रुत्वैवं हनुमन्मुखात् रघुपतेः प्रत्यागतिं तत्क्षणात् आसीदद्भरतानुवर्तनवशात् आरूढकुम्भस्थलाम् श्रुत्वैवं हनुमन्मुखाद् रघुपतेः प्रत्यागतिं तत्क्षणात् आसीदद्भरतानुवर्तनवसादारूढ कुम्भस्थलाम् कालोन्निद्रकदुष्टदानमदिरामाद्यद्विरेफध्वनि श्लाघाचाटुभिरस्तुतेव भवति शत्रुञ्जयः कुञ्जरः कालो निद्रकदुष्णदानमधिरामाद्याद्विरेफध्वनि श्लाघाचाटुभिरस्तुतेव भवतीं शत्रुञ्जयः कुञ्जरः कालोन्निद्रकदुष्णदानमदिरामाद्यद्विरेफध्वनि श्लाघाचाटुभिरस्तुतेव भवतीं शत्रुञ्जयः कुञ्जरः प्रत्यागतस्य भवतीमवलोक्य भर्तुः पादारविन्दसविधे भरतोपनीताम् प्रत्यागतस्य भवतीमवलोक्य भर्तुः पादारविन्दसविधे भरतोपनीताम् प्रत्यागतस्य भवतीम् अवलोक्य भर्तुः पादारविन्दसविधे भरतोपनीताम् पूर्वाभिषेकविभवाभ्युचितां सपर्यां मध्ये सदा मधुरमैथिलराजकन्या पूर्वाभिषेकविभवाभ्युचितां सपर्यां मध्ये सतामकृतमैथिलराजकन्या पूर्वाभिषेकविभवाभ्युचितां सपर्यां मध्ये सतामकृतमैथिलराजकन्या सम्प्रेक्ष्य मैथिलसुता मणिपादरक्षे प्रद्युद्गतस्य भवतीं भरतस्य मौलौ सम्प्रक्ष्य मैथिलसुता मणिपादरक्षे प्रत्युद्गतस्य भवतीं भरतस्य मौळौ सम्प्रेक्ष्य मैथिलसुता मणिपादरक्षे
गतस्य भवतीं भरतस्य मौलौ भरतस्य मौलौ निर्दिश्य सा निभृतमञ्जलिना पुरस्तात् तारादिकः प्रियसखीरशिषत् प्रणन्तुम् निर्दिश्य सा निभृतमञ्जलिना पुरस्तात् तारादिकाः प्रियसखीरशिषत् प्रणन्तुम् निर्दिश्य सा विभृतमञ्जलिना पुरस्तात् तारादिकाः प्रियसखीरशिषत् प्रणन्तुम् तुल्येऽपि देवि रघुवीरपदाश्रयत्वे पूर्वाभिषेकमधिगम्य गरीयसी त्वम् तुल्येऽपि देवि रघुवीरपदाश्रयत्वे पूर्वाभिषेकमधिगम्य गरीयसी त्वम् तुल्येऽपि देवि रघुवीरपदाश्रयत्वे पूर्वाभिषेकमधिगम्य गरीयसी त्वम् तेनैव कल्व भजतां मणिपादरक्षे रक्षः प्लवङ्गमपती भवतीं स्वमूर्ध्ना तेनैव खल्व भजतां मणिपादरक्षे रक्षप्लवङ्गमपती भवतीं स्वमूर्ध्ना तेनैव खल्व भजतां मणिपादरक्षे रक्षः प्लवङ्गमपती भवतीं स्वमूर्ध्ना निर्वृत्तराक्षसचमो मृगया विहारः रङ्गेश्वरः स खलु राघववंशगुप्ता निवृत्तराक्षसचमो मृगया विहारः रङ्गेश्वरः स खलु राघववंशगोप्ता निर्वृत्तराक्षस च मृगया विहारः रङ्गेश्वरः स खलु राघववंशगोप्ता वंशक्रमादुपनतं परमादधानः मान्यं पुनस्त्वयि पदं निदधे स्वकीयम् वंशक्रमादुपनतं पदमाददानः मान्यं पुनस्त्वयि पदं निदधे स्वकीयम् वंशक्रमादुपनतं पदमाददानः मान्यं पुनस्त्वयि पदं निदधे स्वकीयम् तत्तादृशोश्चरणयोः प्रणिपत्य भर्तुः पौरास्त्वया विधृतयोः प्रतिपन्नसत्त्वाः तत्तादृशोश्चरणयोः प्रणिपत्य भर्तुः पौरा त्वया विधृतयो प्रतिपन्नसत्त्वाः तत्तादृशोश्चरणयोः प्रणिपत्य भर्तुः पौरास्त्वया विधृतयोः प्रतिपन्नसत्त्वाः प्राप्ताभिषेकविभवापि पादुके विभवामपि पादुके त्वाम् आनन्दबाष्पसलिलैः पुनरभ्यषिञ्चन् प्राप्ताभिषेकविभवामपि पादुके त्वाम् आनन्दबाष्पसलिलैः पुनरभ्यषिञ्चन् प्राप्ताभिषेकविभवामपि पादुके त्वाम् आनन्दबाष्पसलिलैः पुनरभ्यषिञ्चन् मातस्त्वयैव समये विषमेऽपि सम्यक् राजन्वतीं वसुमतीम् अवलोक्य रामः मातस्त्वयैव समये विषमेऽपि सम्यक् राजन्वतीं वसुमतीमवलोक्य रामः ಏನಾಯ್ತು ಇಂಟರ್ನೆಟ್ ಹೋಯ್ತಾ ಹೇಳು मातस्त्वयैव समये विषमेऽपि सम्यक् राजन्वतीं वसुमतीमवलोक्य रामः सञ्जीवनाय भरतस्य समग्रभक्तेः सत्यप्रतिष्ठमयतैव चकार राज्यम्
सञ्जीवनाय भरतस्य समग्रभक्तेः सत्यप्रतिष्ठवतयैव चकार राज्यम् सञ्जीवनाय भरतस्य समग्रभक्तेः सत्यप्रतिष्ठवतयैव चकार राज्यम् आदावनि प्रतिगतस्य पुरीमयोध्याम् पौलस्त्य हन्तुरभिषेकजलार्द्रमूर्तेः पादावनि प्रतिगतस्य पुरीमयोध्याम् पौलस्त्य हन्तुरभिषेकजलार्द्रमूर्तेः पादावनि प्रतिगतस्य पुरीमयोध्याम् पौलस्त्य हन्तुरभिषेकजलार्द्रमूर्तेः हंसे यथार्थमदिवस्य निजैर्यशोभिः कस्तूरिकेव निहिता वसुधा तव्ययैव हंसे यथार्थमदिवास्य निजैर्यशोभिः कस्तूरिकेव निहिता वसुधा त्वयैव हंसे यथार्थमधिवास्य निजैर्यशोभिः कस्तूरिकेव निहिता वसुधा त्वयैव वसौ चतुर्दश समाः प्रतिविप्रयुक्ता विश्वम्भरा भगवती विधृता भवत्या यासौ यस्सौ वा यासौ वा यासौ यासौ चतुर्दश समापतिविप्रयुक्ता विश्वम्भरा भगवती विधृता भवत्या यासौ चतुर्दश समाप्रतिविप्रयुक्ता विश्वम्भरा भगवती विधृता भवत्या विन्यस्य तां रघुपतेर्भुजशैलशृङ्गे भूयोऽपि तेन सहितां भवती बभारा विन्यस्यतां रघुपतेर्भुजशैलशृङ्गे भूयोऽपि तेन सहितां भवती भभार विन्यस्यतां रघुपतेर्भुजशैलशृङ्गे भूयोऽपि तेन सहितां भवती भभार भवतीम् अंकर भवतीं बभारा ಅಂಕಾರ ಸೊನ್ನೆ ಬಿಟ್ಟೋಗಿದೆ ಭವತೀಂ ಬಭಾರ ಸೇರಿಸ್ಕೊಂಡೆ निस्तीर्ण दुःख जलधेरनघस्य देवी त्वत्सम्प्रयुक्त रघुनाथ पदान्वयेन निस्तीर्ण दुःख जलधे अनघस्य देवी त्वत्सम्प्रयुक्त रघुनाथ पदान्वयेन निस्तीर्ण दुःख जलधे अनघस्य देवी त्वत्सम्प्रयुक्त रघुनाथ पदान्वयेन सद्यः सनन्दनमुखैरपि दुर्निरीक्ष्य साम्राज्य सम्पदपरा भरतस्य जज्ञे सद्यः सनन्दनमुखैरपि दुर्निरीक्ष्य साम्राज्यसम्पदपरा भरतस्य जज्ञे सद्यस्तमुखैरपि दुर्निरीक्षा साम्राज्यसम्पदपरा भरतस्य जज्ञे निर्गत्य देवि भरताञ्जलि पद्ममध्यात् भूयः समागतवती पुरुषोत्तमेन निर्गत्य देवि भरताञ्जलि पद्ममध्यात् भूयः समागतवती पुरुषोत्तमेन निर्गत्य देवि भरताञ्जलि पद्ममध्यात् भूयः समागतवती पुरुषोत्तमेन तद्मेव भद्रमखिलं मणिपादरक्षे पादुश्चकार भवती जगतां त्रयाणाम् पद्मेव भद्रमखिलं मणिपादरक्ष्ये रादुश्चकार भवती जगतां त्रयाणाम् पद्मे भद्रमखिलं मणिपादरक्षे प्रादुश्चकार भवती जगतां त्रयाणाम् रघुपतिमदिरोप्य स्वोचिते रत्नपीठे प्रगुणमभजथास्त्वं पादुके पादपीठम्
रघुपतिमधिरोप्य स्वोचिते रत्नपीठे प्रगुणमभजथास्त्वं पादुके पादपीठम् रघुपतिमधिरोप्य स्वोचिते रत्नपीठे प्रगुणमभजथास्त्वं पादुके पादपीठम् तदपि बहुमतिस्ते तादृशी नित्यमासीत् क्वनु खलु महितानां कल्पते तारतम्यम् तदपि बहुमतिस्ते तादृशी नित्यमासीत् क्वनु खलु महितानां कल्पते तारतम्यम् तदपि बहुमतिस्ते तादृशी नित्यमासीत् क्वनु खलु महितानां कल्पते तारतम्यम् अनुवृत्तरामभावः शङ्के निर्विष्टचक्रवर्तिपदाम् अधुनापि रङ्गनाथः स चमत्कारं पदेन भजति त्वाम् अनुरुत्तरामभावः शङ्खे निर्विष्टचक्रवर्तीपदाम् अधुनापि रङ्गनाथः स चमत्कारं पदेन भजति त्वाम् अनुवृत्तरामभावः शङ्के निर्विष्टचक्रवर्तिपदाम् अधुनापि रङ्गनाथः स चमत्कारं पदेन भजति त्वाम् श्रीरङ्गनाथदिव्यमणिपादुकाभ्यां नमः अथ श्रीनिर्यातना पद्धति श्रीरङ्गनाथदिव्यचरणारविन्दयोः समर्पयामि अथ नवमः वन्दिवैताళिकपद्धति श्रीरङ्गनाथदिव्यमणिपादुकाभ्यां नमः नमस्ते पादुके पुंसां संसारान्नवसेतवे नमस्ते वन्धि वैतालिकपद्धतिः नमस्ते पादुके पुंसां संसारार्णवसेतवे वन्दवैताళिकपद्धतिः नमस्ते पादुके पुंसां संसारार्णवसेतवे यदारोहस्य वेदान्ताः वन्दिवैताళिकाः स्वयम् यदारोहस्य वेदान्ताः वन्दे वैतालिकाः स्वयम् यदारोहस्य वेदान्ता वन्दिवैतालिकाः स्वयम् उचितमुपचरिष्यन् रङ्गनाथप्रभाते उचितमुपचरिष्यन् रङ्गनाथप्रभाते उचितमुपचरिष्यन् रङ्गनाथप्रभाते विधिशिवसनकाद्यान् बाह्यकक्ष्यानिरुद्धान् विधिशिवसनकाद्यान् बाह्यकक्ष्यानिरुद्धान् विधिशिवसनकाद्यान् बाह्यकक्ष्यानिरुद्धान् चरणकमलसेवा सौख्यसाम्राज्यभाजाम् चरणकमलसेवा सौख्यसाम्राज्यभाजाम् चरणकमलसेवा सौख्यसाम्राज्यभाजाम् प्रथमविहितभागां पादुकाम् आद्रियेथाः प्रथमविहितभागां पादुकाम् आद्रियेथाः प्रथमविहितभागां पादुकामाद्रियेथाः पद्माजुष्टं भजतु चरणं पादुका लब्धवारा पद्माजुष्टं भजतु चरणं पादुका लब्धवारा पद्माजुष्टं भजतु चरणं पादुका लब्धवारा प्रत्यासन्नास्तव परिजनाः प्रातरास्तानयोग्याः प्रत्यासन्नास्तव परिजनाः प्रातरास्थानयोग्याः प्रत्यासन्नास्तव परिजनाः प्रातरास्तानयोग्याः अर्धनिद्रानुषङ्गाम् अर्धोन्मेषादधिकसुभगाम् अर्धनिद्रानुषङ्गाम् अर्धोन्मेषादधिकसुभगाम् अर्धनिद्रानुषङ्गाम्
नाभि पद्मे तव नयनयोर्नाथ पश्यन्तु शोभाम् नाभि पद्मे तव यनयोः नाथ पश्यन्तु शोभाम् नाभिपद्मे तव नयनयोर्नाथ पश्यन्तु शोभाम् उपनमति मुहूर्तं शेषसिद्धान्तसिद्धम् उपनमति मुहूर्तं शेषसिद्धान्तसिद्धम् उपनमति मुहूर्तं शेषसिद्धान्तसिद्धम् तदिह चरणरक्षा रङ्गनाथ त्वयैषा तदिह चरणरक्षा रङ्गनाथत्ययैषा त्वयैषा तदिह चरणरक्षा रङ्गनाथ त्वयैषा मृदुपदमधिरूढा मञ्जुभिः सिञ्जितैः स्वैः मृदुपदमधिरूढा मञ्जुभिः सिञ्चितैः स्वैः मृदुपदमधिरूढा मञ्जुभिः सिञ्चितैः स्वैः उपदिशतु जनानामुत्सवारम्भवार्ताम् उपदिशतु जनानामुत्सवारम्भवार्ताम् उपदिशतु जनानामुत्सवारम्भवार्ताम् रङ्गाधीशमरुद्गणस्य मकुटादाम्नाय वृन्दस्य वा रङ्गाधीशमरुद्गणस्य मकुटाधाम्नाय बृन्दास्य वा रङ्गाधीश मरुद्गणस्य मकुटाधाम्नाय बृन्दस्य वा प्रत्यानीय समर्पिता विधिमुखैर्वारः प्रमादागतैः प्रत्यानीय समर्पिता विधिमुखैः स्वारक्रमादागतैः प्रत्यानीय समर्पिता विधिमुखैर्वारक्रमादागतैः वाहारोहणसंवृतं समभरं सम्यग्विनेतुं क्षमा वाहारोहणसंभृतं समभरं सम्यग्विनेतुं क्षमा वाहारोहणसंभृतं श्रमभरं सम्यग्विनेतुं क्षमा लीलासञ्चरणप्रिया स्पृशतु ते पादाम्बुजं पादुका लीलासञ्चरणप्रिया स्पृशतु ते पादाम्बुजं पादुका लीलासञ्चरणप्रिया स्पृशतु ते पादाम्बुजं पादुका वृत्तं क्रमेण बहुधा नियतं विधीनाम् वृत्तं क्रमेण बहुधा नियतं विधीनाम् नियतम् अल्वा याकम्बुयो वृत्तं क्रमेण बहुधा नियतं विधीनाम् वृत्तं क्रमेण बहुधा नियुतं विधीनाम् अर्धं द्वितीयमिदमङ्कुरितं तवान्नः अर्धं द्वितीयमिदमङ्कुरितं तवाह्नः अर्धं द्वितीयमिदमङ्कुरितं तवान्हः नीलासखीभिरुपनीय निवेश्यमाना नीलासखीभिरुपनीय निवेश्यमाना नीलासखीभिरुपनीय निवेश्यमाना मन्तुं प्रभो त्वरयते मणिपादुका त्वाम् मङ्क्तं प्रभो त्वरयते मणिपादुका त्वाम् मङ्क्तुं प्रभो त्वरयते मणिपादुका त्वाम् दिव्याप्सरोभिरुपदर्शितदीपवर्गे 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 रङ्गाधिराजसुभगे रजनीमुखेऽस्मिन् रङ्गाधिराजसुभगे रजनीमुखेऽस्मिन्
रङ्गाधिराजसुभगे रजनीमुखेऽस्मिन् संरक्षिणी चरणयोः सविलासवृत्तिः संरक्षिणी चरणयोः सविलासवृत्तिः ಹೇಳಿ. ಸಂರಕ್ಷಿಣೀ ಚರಣಯೋಃ ಸವಿಲಾಸವೃತ್ತಿಃ नीराजनासनमसौ नयतु स्वयं त्वाम् नीराजनासनमसौ नयतु स्वयं त्वाम् ನೀರಾಜನಾಸನಮಸೌ ನಯತು ಸ್ವಯಂ ತ್ವಾಂ आसनादुचितमासनान्तरं रङ्गनाथ यदि गन्तुमीहसि आसनादुचितमासनान्तरम् रङ्गनाथ यदि गन्तुमीमहे ಆಸನ गन्तुमीहसे ಮಮ ಆಸನೋಚಿತಮಾಸನಾಂತರಂ ರಂಗನಾಥ ಯದಿ ಗಂತುಮೀಹಸೆ मीहसे जगदीश सरिने गन्तुम् ईहसे सन्नतेन विधिना समर्पिता सप्रसादमधिरोह पादुकाम् सन्नतेन विधिना समर्पिताम् सप्रसादमधिरोह पादुकाम् सन्नतेन विधिना समर्पितां सप्रसादमधिरोह पादुकाम् परिजनवनकाभिः प्रेषितः प्राञ्जलिस्त्वाम् परिजनवनिताभिप्रेषितः प्राञ्जलिस्त्वाम् परिजनवनिताभिः प्रेषितः प्राञ्जलिस्त्वाम् प्रणमति मदनोऽयं देवशुद्धान्तदासः प्रणमति मदनोऽयं देवशुद्धान्तदासः प्रणमति मदनोऽयं देवशुद्धां तदासः फणिपतिशयनीयं प्रापयित्री सलीलम् फणिपतिशयनीयं प्रापयित्री सलीलम् फणिपतिशयनीयं प्रापयित्री सलीलम् पदकमलमीयन्ते पादुका पर्युपास्ताम् पदकमलमीयन्ते पादुका पर्युपास्ताम् पदकमलमियन्ते पादुका पर्युपास्ताम् इति निगमवन्दिवचसा समये गृहीतसङ्केतः इति निगमवन्दिवचसा समये गृहीतसङ्केतः इति निगमवन्दिवचसा समये गृहीतसङ्केतः अभिसरति रङ्गनाथः प्रतिपदभोगाय पादुके भवति अभिसरति रङ्गनाथः प्रतिपदभोगाय पादुके भवतीम् अभिसरति रङ्गनाथः प्रतिपदभोगाय पादुके भवतीम् इति वन्दिवैतानिकपद्धति श्रीरङ्गनाथ दिव्यचरणारविन्द्यो समर्पयामि नमः ಇನ್ನೊಂದು ಹತ್ತು ಹೇಳೋಣ ಶೃಂಗಾರ ಪದ್ಧತಿ ಆಯ್ತು ಮಮ್ಮ ಅಥ ಶೃಂಗಾರ ಪದ್ಧತಿ ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿಪಾದುಕಾಭ್ಯಾಂ ನಮಃ ಶೌರ್ಯೇ ಶೃಂಗಾರ ಚೇಷ್ಟಾನಾಂ ಪ್ರಸೂತಿಂ ಪಾದುಕಾಂ ಭಜೆ अथे शृङ्गारपद्धतिः श्रीरङ्गनाथ दिव्यमणिपादुकाभ्यां नमः शौर्ये शृङ्गारचेष्टानां प्रसूतिं पादुकां भजे अथ शृङ्गारपद्धतिः शौरेः शृङ्गारचेष्टानां प्रसूतिं पादुकां भजे यामेश भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः यामेश भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः यामेश भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः प्रणतति दशेन्द्रमौलिमाला मकरन्दार्द्रपरागपङ्किलेन
प्रणत त्रिदशेन्द्रमौळिमाला मकरान्दार्द्रपराग पङ्किलेन प्रणत त्रिदशेन्द्रमौळिमाला मकरन्दार्द्रपरागपङ्किलेन अनुलिम्पति पादुके स्वयं त्वाम् अनुरूपेण पदेन रङ्गनाथः अनुलिम्पति पादुके स्वयं त्वाम् अनुरूपेण पदेन रङ्गनाथः अनुलिम्पति पादुके स्वयं त्वाम् अनुरूपेण पदेन रङ्गनाथः वदात हिमांशुकानुशक्तम् पदरक्षे त्वयि रङ्गिणीः कदाचित् अवदात हिमांशुकानुशक्तम् पदरेक्ष त्वयि रङ्गिणः कदाचित् अवदात हिमांशुकानुशक्तम् पदरक्षे त्वयि रङ्गिणः कदाचित् किमपि स्थितमद्वितीयमाल्यम् विरलावस्थितमौक्तिकम् स्मरामि किमपि स्थितमद्वितीयमाल्यम् विरलावस्थितमौक्तिकम् स्मरामि किमपि स्थितमद्वितीयमाल्यम् विरलावस्थितमौक्तिकं स्मरामि असहाय गृहीतरङ्गनाथाम् अवरोधाङ्गणसिंहिपादुके त्वाम् सहाय गृहीतरङ्गनाथाम् अवरोधाङ्गणसीम्नि पादुके त्वाम् असहाय गृहीतरङ्गनाथाम् अवरोधाङ्गणसीम्नि पादुके त्वाम् सुदृशस्वयमर्चयन्ति दूरात् अवतंसोत्पलवासितैरपाङ्गैः सुदश स्वयमर्चयन्ति दूरात् अवतंसोत्पलवासितैरपाङ्गैः सुदृश स्वयमर्चयन्ति दूरात् अवतंसोत्पलवासितैरपाङ्गैः निर्विश्यमानमपि नूतनसन्निवेशम् कैवल्यकल्पितविभूषणकायकान्तिम् निर्विश्यमानमपि नूतनसन्निवेशम् कैवल्यकल्पितविभूषणकायकान्तिम् निर्विश्यमानमपि नूतनसन्निवेशम् कैवल्यकल्पितविभूषणकायकान्तिम् कालेषु निर्विशसि रङ्गयुवानमेका शृङ्गारनित्यरसिकम् मणिपादरक्षे कालेषु निर्विशसि रङ्गयुवानमेकाम् शृङ्गारनित्यरसिकम् मणिपादरक्ष्ये कालेषु निर्विशसि रङ्गयुवानमेका शृङ्गारनित्यरसिकं मणिपादरक्षे निद्रायितस्य कमितुर्मणिपादके त्वम् पर्यङ्किका परिसरम् प्रतिपद्यमाना निद्रायितस्य कमिथो मणिपादुके त्वम् पर्यङ्किका परिसरम् प्रतिपद्यमाना निद्रायितस्य कमितुर्मणिपादुके त्वम् पर्यङ्किका परिसरं प्रतिपद्यमाना श्वासानिलप्रचलितेन भजस्य भीक्ष्णम् नाभीसरोजरजसा नवमङ्गरागम् श्वासानिलप्रचलितेन भजस्य भीक्ष्णम् नाभीसरोजरजसा नवमङ्गरागम् श्वासानिलप्रचलितेन भजस्य भीक्ष्णम् नाभीसरोजरजसा नवमङ्गरागम् शयितवति रजन्याम् पादुके रङ्गबन्धौ चरणकमलपार्श्वे सादरम् वर्तसे त्वम् शयितवति रजन्याम् पादुके रङ्गबन्धौ चरणकमलपार्श्वे सादरम् वर्तसे त्वम् शयितवति रजन्यां पादुके रङ्गबन्धौ चरणकमलपार्श्वे सादरं वर्तसे त्वम्
वर्तसे त्वं फणिपतिशयनीयादुत्थितस्य प्रभाते प्रथमनयनपातं पावनं प्राप्तुकामा फणिपतशयनीयादुत्थितस्य प्रभाते प्रथमनयनपातं पावनं प्राप्तुकामा फणिपतिशयनीयादुत्थितस्य प्रभाते प्रथमनयनपातं पावनं प्राप्तुकामा चरणकमलसङ्गात् रङ्गनाथस्य नित्यं निगमपरिमलं त्वं पादुके निर्वमन्ति चरणकमलसङ्घात् रङ्गनाथस्य नित्यम् निगमपरिमलं त्वं पादुके निर्वमन्ति चरणकमलसङ्गाद्रङ्गनाथस्य नित्यं निगमपरिमलं त्वं पादुके निर्वमन्ति नियतमतिशयान वर्तसे सावरोधं हृदयमधिवसन्तीं मालिकां वैजयन्तीम् नियतमतिशयान वर्तसे सावरोधम् हृदयमधिवसन्तीं मालिकां वैजयन्तीम् नियतमतिशयाना वर्तसे सावरोधं हृदयमधिवसन्तीं मालिकां वैजयन्ती उपनिषदबलाभिर्नित्यमुत्तंसनीयं किमपि जलधिकन्या हस्तसंवाहनार्हम् उपनिषदबलाभिर्नित्यमुत्तंसनीयम् किमपि जलधिकन्या हस्तसंवाहनार्थम् उपनिषदबलाभिर्नित्यमुत्तंसनीयं किमपि जलधिकन्या हस्तसंवाहनार्थम् तव तु चरणरक्षे देवि लीलारविन्दं चरणसरसिजं तच्चारुचाणूरहन्तुः भवतु चरणरक्षे देवि लीलारविन्दम् चरणसरसिजं तच्चारुचाणूरहन्तुः तव तु चरणरक्षे देवि लीलारविन्दं चरणसरसिजं तच्चारुचाणूरहन्तुः अखिलान्तः पुरवारेष्वनेकवारं पदावनिस्वैरम् अखिलान्तः पुरवारेष्वनेकवारम् पदावनिस्वैरम् अखिलान्तः पुरवारेष्वनेकवारं पदावनिस्वैरम् अनुभवति रङ्गनाथः विहारविक्रान्तिसहचरीं भवतीम् अनुभवति रङ्गनाथः विहारविक्रान्ति सहचरीं भवतीम् अनुभवति रङ्गनाथः विहारविक्रान्तिसहचरीं भवतीम् इति शृङ्गारपद्धति श्रीरङ्गनाथदिव्यचरणारविन्दयोः समर्पयामि रङ्गनाथदिव्यमणिपादुकाभ्यां नमः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादिद्विपहिलो भङ्गपञ्चाननम् विजयतां भुवि श्रीमते रङ्गनाथाय नमः।